भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने तृतीय विभक्ति के बारे में जानकारी प्राप्त की थी। इस पाठ में भी तृतीय विभक्ति के बारे में और जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयम् तृतीया विभक्तेः अभ्यासं कुर्वन्तः अस्म। यत्र सः इत्यस्य अव्ययस्य प्रयोगः भवति तत्र अपि तृतीया विभक्तिः भवति इति ज्ञातवन्तः। इदानीं वयं तस्य एव अभ्यासं कुर्मः। इदानीं अहम् एकं वाक्यं वदामि यत्र तृतीया विभक्तेः एकवचनं रूपम् अस्ति। भवन्तः बहुवचने परिवर्तनं कृत्वा वदन्तु। यथा शिक्षकः छात्रेण सह प्रवासार्थं गच्छति। शिक्षकः छात्रैः सह प्रवासार्थं गच्छति। गुरुः शिष्येण सह अटति। गुरुः शिष्यैः सह अटति। राजा सैनिकेन सह युद्धं करोति। राजा सैनिकैः सह युद्धं करोति। वैद्यः अस्वस्थेन सह संभाषणं करोति। वैद्यः अस्वस्थैः सह संभाषणं करोति। बालकः मित्रेण सह अटति। बालकः मित्रैः सह अटति। राजा कविना सह चर्चां करोति। राजा कविभिः सह चर्चां करोति। राजेशः बन्धुना सह समारंभं गच्छति। राजेशः बन्धुभिः सह समारंभं गच्छति। मार्गदर्शकः पटुना सह विचारविनिमयं करोति। मार्गदर्शकः पटुभिः सह विचारविनिमयं करोति। बालकः भ्रात्रा सह क्रीडति। बालकः भ्रातृभिः सह क्रीडति। सा अग्रजया सह भ्रमति। सा अग्रजाभिः सह भ्रमति। अहं मालया सह कन्दुकं क्रीणामि। अहं मालाभिः सह कन्दुकं क्रीणामि। संचिकया सह लेखनीं स्थापयतु। संचिकाभिः सह लेखनीं स्थापयतु। लता भगिन्या सह कलहं करोति। लता भगिनीभिः सह कलहं करोति। सा सख्या सह पाठं पठति। सा सखीभिः सह पाठं पठति। अत्र एकं कोष्टकम् अस्ति। तत्र केचन शब्दाः सन्ति, तेषां साहाय्येन वाक्यानि रचयामः। सा चलति। धेनुः। सा धेन्वा सह चलति। सा चलति। धेनुः। सा धेन्वा सह चलति। धेनवः। सा धेनुभिः सह चलति। सा तिष्ठति। श्रोता। सा श्रोत्रा सह तिष्ठति। श्रोतारः। सा श्रोतृभिः सह तिष्ठति। सा विहरति। नेता। सा नेता सह विहरति। नेतारः। सा नेतृभिः सह विहरति। सा नेतृभिः सह विहरति। सा नेतृभिः सह विहरति। सा गच्छति। कार्यकर्ता।
सा कार्यकर्तारः गच्छति। कार्यकर्तारः सा कार्यकर्तृभिः सह गच्छति। सा पठति। भ्राता सा भ्रात्रा सह पठति। भ्रातरः सा भ्रातृभिः सह पठति। अत्र युवकः इति अस्ति। युवकः कार्यकर्त्रा सह गच्छति। युवकः कार्यकर्तृभिः सह गच्छति। एवमेव बहूनि वाक्यानि रचयितुं शक्नुमः। इदानीं भवन्तः एव सः इत्यस्य उपयोगं कृत्वा वाक्यानि वदन्तु, यत्र तृतीया विभक्तेः बहुवचनरूपाणि भवेयुः। अभिनेत्रीभिः सर्वे गन्तुम् इच्छन्ति। पुनः वदतु। अभिनेत्रीभिः सह सर्वे गन्तुम् इच्छन्ति। पशुभिः सह कलहः न करणीयः। उत्तमम्। माता पुत्रीभिः सह बन्धुगृहं गच्छति। बालकः क्रीडालुभिः सह प्रचारं करोति। अहं बन्धुभिः सह सम्भाषणं करोमि। राजा सैनिकैः सह युद्धं करोति। उत्तमम्। कार्यकर्तृभिः सह कार्यं करोमि। सैनिकः शत्रुभिः सह युद्धं करोति। सः भ्रातृभिः सह कलहं करोति। वक्तृभिः सह तिष्ठामः चेत् वयमपि वक्तारः भवामः। उत्तमम्। छात्राः गुरुभिः सह चर्चां कुर्वन्ति। पुत्राः मातृभिः सह तिष्ठन्ति। उत्तमम्। अहं मम स्नेहितैः सह क्रीडामि। राजा मुनिभिः सह मन्त्रयति। सः मित्रैः सह सम्भाषणं करोति। सः बालकैः सह क्रीडन्ति। सः बालकैः सह क्रीडति। सः बालकैः सह क्रीडति। वत्साः धेनुभिः सह तिष्ठन्ति। अहं लेखनीभिः सह अङ्कनी लयामि। अहं लेखनीभिः सह अङ्कनीं नयामि। अहं लेखनीभिः सह अङ्कनीं नयामि। सुधाखण्डः। अहं सुधाखण्डेन कृष्णफलके लिखामि। सुधाखण्डेन कृष्णफलके लिखामि। अहं सुधाखण्डेन विना कृष्णफलके लेखितुं न शक्नोमि। विना सुधाखण्डेन विना कृष्णफलके लेखितुं न शक्नोमि। उपनेत्रम्। अहम् उपनेत्रेण विना वाहनं न चालयामि। अहम् उपनेत्रेण विना वाहनं न चालयामि। अहं कर्तर्या विना कागदं कर्तयामि। कर्तर्या विना कागदं कर्तयामि। विना। विना इत्यस्य प्रयोगे अपि तृतीया विभक्तिः भवति, यथा चन्द्रेण विना रात्रिः न शोभते। अभ्यासेन विना अनुत्तीर्णः भवति। दन्तैः विना चर्वणं न शक्यते। केशैः विना शिरः न शोभते। छात्रैः विना अध्यापकः पाठं न करोति। गृहिणीभिः विना गृहं निरर्थकम्। आहारैः विना मुनयः जीवन्ति। इदानीम् एकम् अभ्यासं कुर्मः। अहं चित्रं दर्शयामि, एकवचनवाक्यं वदामि, भवन्तः बहुवचने परिवर्तनं कृत्वा वदन्तु। व्याधः बाणेन विना न प्रहरति। व्याधः बाणैः विना न प्रहरति। चित्रकारः कूर्चेन विना चित्रं न लिखति। चित्रकारः कूर्चैः विना चित्रं न लिखति। कृषिकः हलेन विना न कर्षति। कृषिकः हलैः विना न कर्षति। वणिक् तुलया विना न तोलयति।
कुञ्चिकया विना तालस्य उद्घाटनं न भवति। सम्मार्जन्या विना बालिका स्वच्छतां न करोति। सम्मार्जनीभिः विना बालिका स्वच्छतां न करोति। सम्मार्जनीभिः विना बालिका स्वच्छतां न करोति। सूच्या विना शौचिकः सीवनं न करोति। सूचीभिः वदन्तु। सूचीभिः विना शौचिकः सीवनं न करोति। भुशुण्ड्या विना सैनिकः युद्धं न करोति। भुशुण्डिभिः विना सैनिकः युद्धं न करोति। अब आप जान गए होंगे कि विना इस अव्यय का प्रयोग जब भी किया जाता है तब उससे पहले तृतीय विभक्ति होती है। जैसे इदानीमेकं नूतनं अंशं जानीमः। शालायां छात्राः कोलाहलं कुर्वन्ति। शिक्षकः ताडयति। शिक्षकः कोपेन ताडयति। अहं भक्त्या सरस्वतीं नमामि। भक्तिः भक्त्या। संतोषः संतोषेण। भयं भयेन। कोपः कोपेन। प्रीतिः प्रीत्या। प्रामाणिकता प्रामाणिकतया। एवं संतोषः भयं कोपः प्रीतिः इत्यादीनाम् अपि तृतीया विभक्तिः भवति। इदानीं भवन्तः एतादृशानि वाक्यानि वदन्तु। छात्राः विनयेन व्यवहरन्ति। गुरुः श्रद्धया पाठयति। गुरुः श्रद्धया पाठयति। वदतु। गुरुः श्रद्धया पाठयति। भगिनी स्नेहेन वदति। उत्तमम्। बालकः सन्तोषेण हसति। चोरः लज्जया मुखम् अवनमयति। मल्लः युक्तेन युद्धं करोति। अहं दुःखेन रोदनं करोमि। सेवकः प्रामाणिकतया कार्यं करोति। अहं धनं सम्पाद्य सुखेन जीवामि। उत्तमम्। शिशुः भयेन रोदनं करोति। मन्त्री चातुर्येण कार्यं साधयति। कृषिकः परिश्रमेण जीवति। उत्तमम्। सैनिकः धैर्येण युद्धं करोति। भक्तः भक्त्या पूजयति। बालकः भीत्या धावति। वयम् एतावता बहूनां शब्दानां तृतीया विभक्तेः एकवचनरूपाणि बहुवचनरूपाणि च ज्ञातवन्तः। वयं जानीमः एव द्विवचनरूपाणि अपि सन्ति। तेषां प्रयोगः एवं भवति। हस्तः। अहं हस्तेन कार्यं करोमि। अहं हस्ताभ्यां कार्यं करोमि। अहं नेत्राभ्यां पश्यामि। कर्णाभ्यां शृणोमि। पादाभ्यां चलामि। हस्तः हस्ताभ्यां। नेत्रं नेत्राभ्यां। कर्णः कर्णाभ्यां। पादः पादाभ्यां। अहं गन्धवर्धिकाभ्यां पूजां करोमि। अहं लेखनीभ्यां लिखामि। गन्धवर्तिका गन्धवर्तिकाभ्यां। लेखनी लेखनीभ्यां। मापिका मापिकाभ्यां। अङ्कनी अङ्कनीभ्यां। नदी नदीभ्यां। अहम् इदानीं केषाञ्चन शब्दानां तृतीया विभक्ति एकवचनरूपं वदामि। भवन्तः द्विवचनरूपं वदन्तु। यथा दण्डेन दण्डाभ्यां। मार्गेण
मार्गाभ्याम् वृक्षेण वृक्षाभ्याम् आपणेन आपणाभ्याम् बालकेन बालकाभ्याम् शिक्षकेन शिक्षकाभ्याम् शम्भुना शम्भुभ्याम् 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 गुरुणा गुरुभ्याम् विष्णुना विष्णुभ्याम् स्थालिकया स्थालिकाभ्याम् नलिकया नलिकाभ्याम् महिलया महिलाभ्याम् शाटिकया शाटिकाभ्याम् मापिकया मापिकाभ्याम् सख्या सखीभ्याम् नद्या नदीभ्याम् कूप्या कूपीभ्याम् अङ्गुल्या अङ्गुलीभ्याम् अङ्कन्या अङ्कनीभ्याम् लेखन्या लेखनीभ्याम् घट्या घटीभ्याम् संतोषः आनंदः श्रद्धा आदि शब्दों को भी तृतीय विभक्ति होती है। किं भोः अखिल गृहे कोऽपि नास्ति वा? अहम् एकः एव अस्मि। पिता अम्बया सह संगीतकार्यक्रमं गतवान्, अग्रजा अरुणया सह चित्रमन्दिरं गतवते, अनुजः बालैः सह क्रीडति। भवन्तं विना सर्वेपि गतवन्तः। भवान् मया सह आगच्छतु। मम माता आपणं गत्वा पुष्पाणि आनयतु इति उक्तवती, अहं तु स्यूतं विस्मृतवान् भोः। चिन्ता मास्तु, स्यूतम् अहं ददामि, किन्तु धनेन विना आगतं वा इति पश्यतु। तिष्ठतु, प्रथमं धनम् अस्ति वा इति पश्यामि। अस्ति अस्ति भोः, किञ्चित् जलं ददातु भोः। जलं किमर्थं, चायमेव ददामि। भवान् चायं शर्करया सह पिबति वा उत शर्करया विना? अहं तु शर्करया सह एव पिबामि। मास्तु भोः, किमर्थं भवतः क्लेशः? क्लेशः नास्ति, मम अपि इदानीं चायपानसमयः, मया सह चायं पिबतु, आगच्छतु। अस्तु तर्हि। वयम् इदानीम् एकं सुभाषितं शृणुमः। गङ्गा पापं शशे तापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गङ्गा पापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। घ्नन्ति सन्तो महाशयाः। श्रुतस्य सुभाषितस्य अर्थः एवमस्ति, गङ्गानद्यां यः स्नानं करोति तस्य पापपरिहारः भवति, गङ्गा तस्य पापं नाशयति, तथैव चन्द्रः अस्माकं तापं परिहृत्य शैत्यम् उत्पादयति, एवमेव कल्पवृक्षः अपि अस्माभिः याचितान् सर्वान् अभिलाषान् पूरयति। एतत् सर्वं जगत्प्रसिद्धमेव, किन्तु सज्जनानां तु न तथा। तेषां सहवासेन अस्माकं पापं तापः दैन्यं सर्वमपि परिहृतं भवति, तादृशं सामर्थ्यम् अस्ति तेषु। सुभाषित का अर्थ ये है, गंगा केवल पाप हरण करती है, चंद्रमा केवल शरीर ताप हरण करता है, तथा कल्पवृक्ष केवल दीन अवस्था नष्ट करता है, मगर संत अकेले ही यह पाप ताप और दारिद्र्य नष्ट करते हैं। अहम् इदानीम् एकं कथां कथयामि। शङ्खः लिखितः च
सहोदरौ तौ द्वौपि नद्याः तीरे पृथक् पृथक् आश्रमं निर्वाय तपः कुरुतः कदाचित् लिखितः अग्रजं शंखं द्रष्टुं अग्रजस्य आश्रमं आगच्छति पादाभ्यां आगतवान् इत्यनेन सः अत्यन्तं श्रान्तः भवति तस्य महती बुभुक्षा अपि भवति तदा सः आश्रमे पश्यति सर्वत्र वृक्षाः सन्ति वृक्षेषु बहूनि फलानि सन्ति सः वृक्षात् फलानि उत्पाट्य एकस्य वृक्षस्य अधः उपविश्य खादनम् आरब्धवान् तावता बहिर्गतः शङ्खः आश्रमं प्रत्यागतः आगतम् अनुजं दृष्ट्वा सन्तोषेण कुशलप्रश्नान् पृष्टवान् अनन्तरं तस्य पुरतः विद्यमानानि फलानि दृष्ट्वा बहु लिखिता एतावन्ति फलानि कुत्र आसन् इति पृष्टवान् तदा लिखितः भवतः आश्रमे एव मम महती बुभुक्षा आसीत् अतः फलानि उत्पाट्य स्वीकृतवान् भवानपि खादतु इति दातुम् आगतवान् तदा कुपितः शङ्खः फलस्वीकरणं निराकृतवान् अग्रजस्य कोपं दृष्ट्वा लिखितः आश्चर्यचकितः सः अग्रजं पृष्टवान् भोः अग्रज किमर्थं भवान् कुपितः अहं कम् अपराधं कृतवान् इति तदा शङ्खः वदति भवान् माम् अपृष्ट्वा एव उद्यानस्थानि फलानि स्वीकृतवान् कमपि अपृष्ट्वा कस्यचित् वस्तुस्वीकरणं चौर्यमेव सः तु महान् अपराधः एव इति अग्रजस्य वस्तु स्वीकर्तुम् अनुजस्य अधिकारः अस्ति एव खलु इति पृष्टवान् लिखितः तदा शङ्खः उक्तवान् लिखिता अग्रजस्य वस्तु अपि अपृष्ट्वा स्वीकरोति चेत् तत् चौर्यमेव तदर्थं भवता दण्डः अनुभोक्तव्यः एव इति तदा लिखितः उक्तवान् अस्तु मम अपराधस्य निमित्तं भवान् यं दण्डं ददाति तम् अहम् अनुभोक्तुं सिद्धः अस्मि इति तदा शङ्खः वदति दण्डं दातुम् अहं न समर्थः मम सः अधिकारः नास्ति भवान् अस्य राज्यस्य महाराजस्य समीपं गच्छतु सः उचितं निर्णयं करोति अग्रजस्य वचनानुसारं लिखितः महाराजस्य समीपं गतवान् सर्वं निवेदितवान् च महाराजः सर्वं श्रुत्वा हसित्वा भोः भवान् भवतः अपराधं स्वयम् अङ्गीकृतवान् अस्ति तदेव महद्दण्डनम् इति उक्तवान् तदा तद् निराकुर्वन् लिखितः उक्तवान् न अहम् एतद् न अङ्गीकरोमि मह्यं दण्डः दातव्यः एव तदा एव मम तृप्तिः भवति इति अस्तु तर्हि अस्माकं राज्यस्य नियमानुसारं भवतः हस्तद्वयमपि कर्तनीयं भवति इति महाराजः निर्णयम् उक्तवान् लिखितः शान्तेन मनसा तद् अङ्गीकृतवान् अनन्तरं राजभटैः तस्य हस्तद्वयमपि कर्तितम् लिखितः दण्डनं प्राप्य पुनश्च अग्रजस्य आश्रमं प्रत्यागतवान् अग्रजम् उक्तवान् च अग्रज पश्यतु अहं दण्डनं प्राप्य आगतवान् अस्मि इति तदा शङ्खः अनुजस्य दुर्गतिं दृष्ट्वा क्षणकालं यावद् अश्रूणि स्रावितवान् अनन्तरम् उक्तवान् लिखिता भवान् धन्यः गच्छतु नद्यां स्नानं कृत्वा सूर्याय अर्घ्यं ददातु इति उक्तवान् लिखितः अग्रजस्य वाक्यं श्रुत्वा आश्चर्यचकितः तथापि सः नदीं गतवान् देवं स्मरन् नद्यां स्नानं कृतवान् अहो आश्चर्यं तस्य कर्तितं हस्तद्वयमपि पुनरागतम् लिखितः सन्तोषेण सूर्याय अर्घ्यं दत्तवान् पुनः आश्रमं प्रत्यागत्य अग्रजम् उक्तवान्
अग्रजा भवतः तपसः फलेन मम हस्तद्वयमपि पुनरागतम्। तदा शंखः प्रीत्या अनुजम् आलिङ्ग्य भवतः शुद्ध व्यवहारस्य कारणादेव हस्तौ पुनरागतौ। तत्र मम तपसः कारणं किमपि नास्ति, पापस्य प्रायश्चित्तमेव परिहारः इति उक्तवान्। यस्याः नद्याः कारणतः लिखितः हस्तौ पुनः प्राप्तवान् तस्याः नद्याः नाम तदनन्तरं बाहुदा इत्येव प्रसिद्धं जातम्। कथायाः अर्थं ज्ञातवन्तः किल? आम् ज्ञातवन्तः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ अब ये पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे, तब तक के लिए धन्यवाद।